श्रीगणेशाय नमः। अथ श्रीगणेशपुराणे उपासनाखण्डे श्रीगणेशाष्टकम्। यतोऽनन्तशक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः सदा तं गणेशं नमामो भजामः। यतश्चाविरासी जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेन्द्रादयो देवसङ्घा मनुष्या सदा तं गणेशं नमामो भजामः सदा तं गणेशं नमामो भजामः। यतो वह्निभानुभवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावराजङ्गमावृक्षसङ्घा सदा तं गणेशं नमामो भजामः सदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरायक्षसङ्घा यतश्चारणावारणाश्वापदाश्च यतः पक्षिकीटा यतो वीरुधश्च सदा तं गणेशं नमामो भजामः सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भट्टविघ्नास्तथानेकरूपा यतः शोकमोहौ यतः काम एव सदा तं गणेशं नमामो भजामः सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनानां सदा तं गणेशं नमामो भजामः सदा तं गणेशं नमामो भजामः।
यतो वेदवाचो विकुण्ठामनोभिः सदा नेति नेतीति यत्ता गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः सदा तं गणेशं नमामो भजामः।